चतुर्थस्कन्धः अथ चतुर्थोऽध्यायः फोर्थ चैप्टर श्लोक 1 मैत्रेय उवाच एतावदुक्त्वा विरराम शङ्करः मत्यङ्गनाशं युभयत्र चिन्तयन् सुहृद्दिक्षुः परिशङ्किता भवान् निष्क्रामते निर्विशति द्विधाससा सौहृद्यदीक्षा प्रतिघातदुर्मणाः श्रेयसादृदति अश्रुकलातिविह्वला भवं भवान्य प्रतिपूरुषं वृषा प्रधक्ष्यति वैक्षत जातवे पथुः ततो विनिष्पत्य सती विहाय शोकेन रोषेण च दूयता हृदा गात्रैन विमूढधि गृहान् प्रेम्नात्मनो योर्धमदसात् प्रेम्नात्मनो यो अर्धमदात् सतां प्रियः अन्वगच्छन् द्रुतविक्रमां सती सतीं एकां சொல்லுங்க இன்னொரு வாட்டி एकां त्रिनेत्रानुचरा सहस्रशः सपार्षद यक्षामणिमदादयः वृषेन्द्रास्तरसा गतव्यथाः
कारिका कन्दुकदर्पणां भुजश्वेतातपत्र व्यजनस्रगादिभिः गीतायने दुन्दुभिशङ्खवेणुभिः कृशेन्द्रमारोप्य विटङ्किताययुः ब्रह्मघोषोर्जित यज्ञवैशसम् विप्रश्चिजुष्टं विबुधैश्च सर्वशः वृद्धार्वय काञ्चन दर्भचर्मभिः विसृष्टभाण्डं यदनं समाविशत् ताम् आगतां तत्र न कश्चनाद्रियत् विमालितां यज्ञकृतो वया जनः ऋते स्वस्वे वै जननीं च सादराः प्रेमाश्नुकण्ड्यः परिशश्वजुन्मुदा सौन्दर्य संप्रश्न समर्थवर्तया मात्रा च मातृष्वसृभिश्च सादरम् दत्तां सपर्यां वरमासनं च सा दत्तपित्रा प्रतिबन्धिता सती रुद्रभागं तमवेक्ष्य चाध्वरम् पुत्रा च देवी कृतहेननं विभो
अनावृतायक्य सदस्यधीश्वरी शिखोपलोकानि वदक्ष्यतीरुषा जगर्ह सामर्ष विपन्नया गिरा शिवद्विषं धूमपतस्वमस्मयम् तेजसा भूतगणान् समुत्थितान् निगृह्य देवी जगतो विषण्वदः श्री हरये नमः।